सर्वेषां नमस्काराः। पाणिनीयसिद्धान्ताः इत्यत्र मया शाब्दबोधविषये किञ्चिदिव वक्तुम् इष्यते। सामान्यतः शाब्दबोधः कथं भवति इत्यत्र शाब्दबोधः इति प्रथमान्तार्थमुख्यविशेषकशाब्दबोधः इति नैयायिकाः वदन्ति। एवं व्यापारमुख्यविशेषकः शाब्दबोधः इति वैयाकरणाः वदन्ति। प्रत्ययार्थस्य भावनारूपस्यार्थस्य मुख्यविशेष्यत्वं भवति इति मीमांसकाः वदन्ति। वस्तुतः तत्र एवं प्रत्ययार्थकर्तृविशेष्यकशाब्दबोधः इत्यपि कश्चित् नूतनः अपि विषयः। नूतनः इत्युक्ते प्रसिद्धाः ये त्रयः वादाः वर्तन्ते, व्यापारमुख्यविशेष धात्वर्थव्यापारमुख्यविशेष्यकबोधवादिनः वैयाकरणाः, प्रत्ययार्थभावनामुख्यविशेष्यकबोधवादिनः मीमांसकाः, एवं प्रथमान्तार्थमुख्यविशेष्यकशाब्दबोधवादिनः नैयायिकाः इति त्रयं मतत्रयं वर्तते। तदपेक्षया प्रत्ययार्थकर्तृविशेष्यकशाब्दबोधवादिनः इति अपि सन्ति इति चतुर्धा अत्र विभागः अस्ति। अहं किं वक्तुमिच्छामि इत्युक्ते, यद्यपि ईदृशाः बोधाः तत्तत् स्थलानुगुणं भवन्ति, भिद्यन्ते च। चैत्रः गच्छति इत्यत्र चैत्रस्यैव विशेष्यत्वं भवति इति नैयायिकाः वदन्ति। एवं गमनस्यैव विशेष्यत्वम् इति वैयाकरणाः वदन्ति। एवं भावनायाः नाम कृतिरूपायाः भावनायाः एव विशेष्यत्वम् इति मीमांसकाः वदन्ति। कर्ता एव विशेष्यतया बोध्यते इति नवीनमतं वर्तते। तत्र इदम् एकं कारणम् अस्मासु अवगन्तुं शक्यते। यदा कृदन्तप्रयोगाः अस्माभिः प्रयुज्यन्ते तदानीं प्रथमान्तार्थमुख्यविशेष्यकबोधः भवति। यतः व्याकरणमतरीत्या कृदन्तस्थले प्रत्ययार्थस्यैव प्राधान्यं। चैत्रः पाचकः इत्यादिषु पाचकः इत्यस्ति चेत् तदानीं ण्वुल् प्रत्ययस्य अर्थः यः कर्ता इति सः एव प्रधानः इति लभ्यते, सः एव प्रधानः इति बोध्यते, प्रथमान्तार्थस्यैव प्राधान्यम्। तर्हि प्रादेशिकभाषासु, अर्थात् अहं दाक्षिणात्यभाषाणां विषये, दक्षिणभारतीयभाषाणां विषये वदन् अस्मि। तत्र दक्षिणभारतीयभाषासु किं भवति, प्रथमान्तार्थस्यैव प्राधान्यम् अनुभूयते। अत एव इदानीं यद्यपि वैयाकरणमतं वयं पठामः तथापि पाठयामश्च, व्याकरणमतानुरोधेन धात्वर्थव्यापारमुख्यविशेष्यकः बोधः भवति इति पाठेषु वदामः, किन्तु अस्माभिः अनुभूयते तु प्रथमान्तार्थमुख्यविशेष्यक एव बोधः। प्रथमान्तार्थमुख्यविशेष्यकः बोधः किमर्थम् अनुभूयमानः अस्ति इत्युक्ते, कृदन्तस्थले अथवा संज्ञास्थले तस्यैव प्राधान्यम् अनुभूयते। प्रादेशिकभाषासु तथा अनुभूयते। नाम चैत्रः ग्रामं गच्छति इत्युक्ते तेलुगु भाषया वक्तव्यं चेत् चैत्रुडु ग्रामानिकि वेळ्ळुचुन्नाडु। वेळ्ळुचुन्नाडु इत्यत्र वेळ्ळु इति क्रियापदं वर्तते। वेळ्ळु इति क्रियापदं वर्तते। तत्र वेळ्ळुचुन्नाडु इति क्रियापदे लिङ्गबोधकप्रत्ययः अस्ति। यथा कृत्प्रत्ययस्थले पाचकः अथवा पाचिका अथवा पाचकं यन्त्रं वस्तु इति। पाचकः इति यदा उच्यते तदानीं क्रियापदे एव पुंस्त्वं भासते। पाचिका इति यदा उच्यते तदानीं क्रियापदे एव स्त्रीत्वं भासते। एवं पाचकं किञ्चित् यन्त्रम् इत्यादिषु क्रियापदे एव नपुंसकत्वमपि भासते। इदं यद् भानं वर्तते, नाम लिङ्गविशिष्टतया भानं, तद्भानं प्रादेशिकभाषासु आगतम्। अथवा प्रादेशिकभाषासु वयम् अत्यन्तम् अभ्यासं कृतवन्तः इति कृत्वा इदानीं संस्कृतवाक्येभ्यः अपि वयं तादृशमेव बोधम् अनुभवामः।
अतः कन्नड भाषया वा तेलुगु भाषया वा हिंदी भाषया वा गुर्जर भाषया वा सर्वत्रापि लिंगबोधक प्रत्ययः क्रियापदे अस्ति। वस्तुतः आंग्ले तथा नास्ति। ही गोस् टू स्कूल, ही इज गोइंग टू स्कूल। अतः जीवो गो इति यः धातुर्वर्तते तेन तत्र लिंगं न ज्ञायते। नाम सः पुमान् वा इति न ज्ञायते। कुतः ऐ वै यू दे इति आगतं चेत् तत्र अन्या रीतिः, ही शी इट् इति अस्ति चेत् तदानीम् अन्या। एवञ्च कदाचित् वचनं ज्ञायते, ही गोस् अथवा दे गो, किन्तु गो इत्यनेन क्रियावाचकपदेन तत्र लिङ्गं किम् इति न ज्ञायते। संस्कृतेऽपि तिङन्तेन यथा गच्छति इति उच्यते तदानीं तत्र लिङ्गं किम् इति न ज्ञायते। चैत्रः गच्छति, चैत्रा गच्छति अथवा वाहनं गच्छति इति अनेन पदेनैव तद् अवगन्तव्यम्। संस्कृतभाषातः एव प्रादेशिकभाषासु ईदृश लिङ्गविशेषकबोधः अर्थात् प्रथमान्तार्थमुख्यविशेषकबोधः आगतः। प्रथमान्तार्थमुख्यविशेषकबोधः यदा अत्र भाषासु प्रादेशिकभाषासु आगतः तत्रापि मुख्यविशेषकबोधः इति उच्यते। मुख्यविशेषकबोधः इत्युक्ते विशेष्याणां मध्ये विशेष्यत्वं वर्तते इति। यतः संख्यानिष्ठप्रकारतानिरूपितविशेष्यता कर्तरि अस्ति, अथवा संख्यानिष्ठप्रकारतानिरूपितविशेष्यता कर्मणि अस्ति, अथवा कालनिष्ठप्रकारतानिरूपितविशेष्यता व्यापारे अस्ति, अथवा फलनिष्ठप्रकारतानिरूपितविशेष्यता व्यापारे अस्ति। एवं विशेष्यताः एवं भिन्न भिन्नाः वर्तन्ते। तासां विशेष्यतानां मध्ये प्रथमान्तार्थस्यैव विशेष्यत्वम् इति नैयायिकाः वदन्ति, यत् प्रादेशिकभाषायामपि अस्ति। नैयायिकाः वदन्ति इत्यत्र आशयः पाणिनीयाः न वदन्ति इति न। प्रथमान्तार्थस्य यदा तिङन्तं नास्ति तदानीं प्रथमान्तार्थस्य प्राधान्यं वैयाकरणाः अपि वदन्ति एव। क्वचित् तिङन्तस्थलेपि प्रथमान्तार्थस्यैव प्राधान्यम् इति वर्तते। ऊषा, तेर, चक्र, पेच इत्यत्र क्व यूयं तीर्णाः तीर्णवन्तः, क्व यूयं पक्ववन्तः इति भाष्ये विवरणमस्ति। तर्हि चक्र इत्यत्र क्व यूयं कृतवन्तः, एवं पक्ववन्तः इति प्रथमान्तार्थस्य तत्र विशेष्यतया बोधः दृश्यते भाष्यकाराणां वचने। एवमेव ह्रस्वो नपुंसके प्रातिपदिकस्य इति सूत्रे इह रमते कुलम् इत्यत्र क्रियाप्रधानम् इति भाष्यकारैः कण्ठतः उक्तं, महाभाष्यकारैः। भावप्रधानमाख्यातम् इत्यपि उक्तम्। एवञ्च लटश्चतुर्षानचौ अप्रथमासमानाधिकरणे इति वदतः पाणिनेः अपि किमस्ति, प्रथमान्तार्थस्यापि प्राधान्यं भवति इति लक्ष्यते। किमर्थम्? अप्रथमासामानाधिकरण्यं कदा भवति? पचन्तं चैत्रं पश्य त्वम् इति यदा उच्यते तदानीमेव अप्रथमासामानाधिकरण्यं भवति। पचन् कः वर्तते? चैत्रः अस्ति, किन्तु पाककर्तृरूपः अयं चैत्रः दृशिक्रियायां कर्मतया अन्वयति। तर्हि पचन्तं चैत्रं पश्य त्वम् इति यदा उच्यते अप्रथमासामानाधिकरण्यम् इति उच्यते। तर्हि अप्रथमासामानाधिकरण्यं कदा लभ्यते इत्युक्ते एतादृशक्रियावान् कश्चित् पदार्थः शत्रन्तबोध्यः सः अन्यस्यां क्रियायां भवति चेत् तदानीमेव तत्र शत्रुप्रत्ययः भवति इति उक्तम्। अस्तु, प्रथमासामानाधिकरण्यम् अस्ति चेदपि क्वचित् भवति इत्यपि उक्तं। चैत्रः पचन् अस्ति इत्यादिषु। किन्तु मुख्यं यद् अप्रथमासामानाधिकरण्यं तस्य तु प्रथमान्तार्थस्थले एव भवति। एवञ्च प्रथमान्तार्थस्य प्राधान्यम् इति क्व यूयं पक्ववन्तः, क्व यूयं तीर्णवन्तः इत्यादि स्थले वर्तते। एवमेव तदधीते तद्वेद इत्यत्र व्याकरणम् अधीते वेद वा वैयाकरणः इत्यादिषु अपि वैयाकरणः इत्यादिषु अपि प्रथमान्तार्थस्यैव प्राधान्यम् इति
लभ्यते तिङन्तस्थलेपि। नो चेत् व्याकरणाध्ययनं वैयाकरणः इति वक्तव्यं। व्याकरणाध्ययनं वैयाकरणः न भवति, व्याकरणाध्ययनवान् एव वैयाकरणः भवति। एवञ्च प्रथमान्तार्थमुख्यविशेष्यकबोधः तदधीते तद्वेद इति निर्देशं कृतवता पाणिनिना सूचितप्रायमेव वर्तते इति लभ्यते। यः इदानीं प्रादेशिकभाषासु वर्तते प्रथमान्तार्थस्य प्राधान्यम् इति सः वर्तते। इदानीम् अस्माकं बोधक्रमे प्रथमान्तार्थस्य प्राधान्यं किमर्थम् अनुभूयते इत्युक्ते तथा वयं प्रादेशिकभाषासु शिक्षणं प्राप्तवन्तः। अतः लड़की जा रही है, लड़का जा रहा है एवमुच्यते। तर्हि तत्रापि जा रही, जा रहा एवं तत्र लिङ्गबोधकप्रत्ययः क्रियापदे अस्ति। क्रियापदे अस्ति इति कृत्वा अस्माभिः यः बोधः प्राप्यते, नाम वस्तुतः तादृशः बोधः संस्कृतात् आगतः, प्रथमान्तार्थस्य बोधः इति। सः सिद्धान्तरूपो वा न वा इति विचारः अन्यः। भाष्ये त्रयः अपि प्रकाराः सन्ति। व्यापारस्य मुख्यविशेष्यत्वम् इति एकत्र वर्तते, इह रमते इति ह्रस्वो नपुंसके प्रातिपदिकस्य सूत्रे, एवं हेतुमति च इति सूत्रे अथ कः पचेः प्रधानोऽर्थः यासौ तण्डुलानां विक्लित्तिः इति कथनेन फलस्य विशेष्यत्वम् इति तत्र लभ्यते। क्व यूयं पक्ववन्तः इति एवं तदधीते तद्वेद इति भाष्यानुरोधेन प्रथमान्तार्थस्य प्राधान्यम् इति लभ्यते। किन्तु इदं प्रथमान्तार्थस्य प्राधान्यम् इति यत् स्थलं पूर्वपक्षरूपम् इति वैयाकरणाः वदन्ति, किन्तु तत् प्रसिद्धतां प्राप्तम्। अतः किं जातं, यदा प्रसिद्धतां प्राप्नोति प्रादेशिकभाषासु सा रीतिः एव अनुसृता वर्तते। अतः प्रथमान्तार्थस्यैव प्राधान्यम् इति इदानीम् अस्माभिः अनुभूयते। केवलं व्याकरणकक्ष्यासु व्याकरणसङ्गोष्ठीष्वेव अस्माभिः उच्यते व्यापारमुख्यविशेष्यकबोधः वैयाकरणानां मते इति केवलं सभासु इदम् अस्ति। किन्तु अस्माकं चिन्तने तु किं भवति, मातृभाषया स्वभाषया या चिन्तनरीतिर्भवति तच्चिन्तनानुगुणमेव वयं संस्कृते वदामः। इदं स्वाभाविकं न। अस्माभिः यद् बोधरूपं प्राप्यते, यः बोधः प्राप्यते सः स्वाभाविकः न, किन्तु मातृभाषा प्रभावेण वर्तते। अतः चैत्रः गच्छति इत्यत्र चैत्र इस् गोयिङ्ग् इत्यनेन तत्र वस्तुतः कः का किम् इति न ज्ञायते, चैत्रः इत्यनेनैव ज्ञायते। तद्वत् आङ्ग्लेपि चैत्रः गच्छति इत्यत्र वस्तुतः व्यापारमुख्यविशेष्यकबोधः प्राप्तव्यः अस्ति, किन्तु प्रथमान्तार्थस्य विशेष्यता अस्माभिरनुभूयते। किमर्थम् अनुभूयते इत्युक्ते कृदन्तादिस्थले प्रथमान्तार्थस्य तदधीते तद्वेद इत्यत्र प्रथमान्तार्थस्य प्राधान्यमस्ति। सः बोधक्रमः लोके अत्यन्तं प्रसिद्धतां प्राप्तः। तदनुगुणमेव मातृभाषासु प्रथमान्तार्थस्यैव प्राधान्यम् इति लभ्यते। प्रथमान्तार्थस्यैव प्राधान्यम् इति यदा मातृभाषासु अनुभूयमानं वर्तते, इदानीम् अस्माभिः संस्कृतवाक्यं श्रुतं चेदपि तन् मातृभाषा द्वारा एव मातृभाषया सह संवादं प्राप्यैव अस्माभिः बोधः अनुभूयते इति कृत्वा अस्माभिः इदानीं प्रथमान्तार्थस्यैव विशेष्यतया बोधे अनुभवः अनुभूयमानः वर्तते। इति प्रथमान्तार्थमुख्यविशेष्यकशाब्दबोधवादिनां नैयायिकानाम् इति उच्यते। बोधवादिनां नैयायिकानां मते एव अयं क्रमः इति यदुच्यते तत् वैयाकरणैरपि पूर्वम् उक्तमेव। वैयाकरणाः अपि क्वचित् तथा वदन्ति, यतः बोधः अस्माभिः कथञ्चित् नियन्तुं न शक्यते। तथा व्युत्पन्नानां तादृशाः बोधाः भवन्ति। एवञ्च प्रथमान्तार्थमुख्यविशेष्यकबोधः वैयाकरणैः तत्र पूर्वपक्षरूपेण उक्ताः इति यदुच्यते तत् पूर्वपक्षो वा अथवा सिद्धान्तो वा इत्यत्रापि महान् विचारः वर्तते।
किन्तु ग्रन्थेषु तु तथा एवं लटश्चतुर्षानचो प्रथमा समानाधिकरणे इति कथा यथा सूत्रकारेण तत् सूचितम् एवमेव भाष्यकारेणापि तत् सूचितं वर्तते यत् एतेषामपि प्राधान्यं क्वयूयं तीर्णवन्तः क्वयूयं पक्ववन्तः इति कथयद्भिः भाष्यकारैरपि तत् सूचितं वर्तते। एवमेव इदानीं लोकेपि तथैव अनुभूयमानं वर्तते। प्रथमान्तार्थमुख्यविशेषकः शब्दबोधः विशिष्य दक्षिणभारतीयभाषासु एवम् अनुभूयते इति एकः अंशः। तथैव सकर्मकाः अकर्मकाः इत्यत्रापि अयमपि विषयः अस्माभिः किञ्चित् चिन्तनीयः वर्तते यत् पाणिनीयव्याकरणे सकर्मकः नाम कः इत्युक्ते कर्मणा सहितः सकर्मकः इति उच्यते। कर्मणा सहितः इत्युक्ते कर्म इत्यनेन किं नाम सकर्मकत्वम् इति फलव्यापारयोः उभयोः एकत्र अस्ति चेत् स्थितिः तदानीं सः अकर्मकः। फलव्यापारयोः भिन्नं भिन्नम् अधिकरणम् अस्ति चेत् सः सकर्मकः इत्युक्तं। फलव्यापारयोरेकनिष्ठतायाम् अकर्मकः धातुस्तयोर्धर्मिभेदे सकर्मक उदाहृतः। तर्हि आङ्ग्लेपि ट्रान्सिटिव् वर्ब् इति उच्यते। ट्रान्सिटिव् वर्ब् इत्युक्ते तत्र क्रियायाः एकतः अन्यत्र गमनं यदि अस्ति, if the action takes from one place to another, if the action moves from one to another place, then it will be a transitive verb इति उच्यते तैः आङ्ग्लेयैः। इत्युक्ते कः आशयः सपरिस्पन्दसाधना क्रिया इति उच्यते। एवञ्च तत्र किं भवति, फलस्य अधिकरणम् अन्यद् भवति, व्यापारस्य अधिकरणम् अन्यदेव भवति। अतः पश्यति इत्युक्ते यथा दृशिर्धातोः अर्थः वेदान्तिभिः उच्यते तद् अत्रापि आङ्ग्लपरिभाषया अपि तद् वक्तुं शक्यते। किमर्थम्, अन्तःकरणम् इन्द्रियद्वारा तद्देशं गच्छति इति उच्यते। सो अयं दृशिधातुः सकर्मकः इति उच्यते। आङ्ग्लेपि सकर्मकतया एव व्यवहरति। एवमेव केनचित् कारणेन केचन धातवः सकर्मकाः भवन्ति चेदपि तत्र कंटिन्यूस टेन्स इति न भवन्ति इति आङ्ग्लेपि तथा वर्तन्ते। सी इत्यादयः ये वर्तन्ते तत्र सकर्मकत्वं न व्यवह्रियते। एवम् अत्रापि क्वचित् स्थले न व्यवह्रियते। एवं संस्कृततः प्रकारविशेषः संस्कृतभाषायाम् आश्रियमाणः वर्तते। छात्रो धावति आह्वया इत्यादिषु व्यापारस्य विशेषत्वं वक्तुं न शक्यते। अतः वैयाकरणसिद्धान्तः, अहं व्याकरणग्रन्थान् एव पाठयामि, व्याकरणसिद्धान्तः अपि मया उच्यते। तेन सह मया एवमपि वक्तुम् इष्यते, सर्वत्र व्यापारमुख्यविशेषकबोधः इति तु नास्ति इति तावदेव अहं वक्तुम् इच्छामि। नमस्काराः।